श्री गणपति अथर्वशीर्ष। ओम भद्रं कर्णाभिः शृणुयाम देवः भद्रं पश्येमाक्षभिः यजत्रः स्थिरैरत्रो तुष्टो वातु भूमिः व्यशं ददित यदातु। ओम स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्वदेवेदाः स्वस्ति न क्षाद्यो अरितमेष्टमिः स्वस्ति न बृहस्पतिर्धातु। ओम शांति शांति शांति। अथ श्री गणेशाथर्वशीर्ष व्याख्यानम्। ओम नमस्ते गणपते त्वमेव प्रत्यंश त्वमेव प्रत्यंश तत्त्वमासि त्वमेव केवलं धर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखविद ब्रह्मासि त्वां सदा दात्मासि नित्यं सत्ऋतं वच्मि सत्यं वच्मि अवत्वामाम् अववक्ताराम् अवश्रोताराम् अवदाताराम् अवधाताराम् अवानुचानमः शिष्यम् अवपश्चातम् अवपुरुषास्तातम् अवैरात्तातम् दक्षिणातातम् अवचोतार्तातम् अवाधरातातं सर्वते मा पाहि पाहि सम्मतां त्वां वाङ्मयं चिन्मयः वाङ्मयदत्ता ब्रह्मणया त्वां सच्चिदानन्दं तृतीयसि त्वां प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो वियासि सर्वजगतातिवृत्ते जायते सर्वजगताति वस्तिस्थास्थिति सर्वजगताति त्वयि लयेशमेष्यति सर्वजगताति त्वयि प्रत्यक्षि त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पादिनिः त्वं गुणत्रयातातः त्वं वस्थात्रयातः त्वं देहयात्रितः त्वं कालरात्रितः त्वं मूलधरतिस्थोतः नित्यं त्वं शक्तित्रयात्मकः त्वं यज्ञोत्तदहतिं नित्यं त्वां ब्रह्मां त्वां विश्वत्तं रुद्रत्वमित्यं अग्नित्वं वायुस्तं सूर्योस्तं चन्द्रमास्तं ब्रह्मभुवर्स्तोत्रं गणादीं पूर्वमुच्चायां वर्णादिः तदनन्तरम् अनुस्वारः परतरः अर्धदुलन्तरस्थितं तोरं ऋणम् एव मनुस्वरूपं गकारः पूर्वरूपम् आकरो मध्यपरूपम् अनुस्वार पश्चातं बिन्दुरतरूपं नादसाधनं संहितां सन्धिसौष्या गणेशविद्याः गणकऋषिः निच्छृद गायत्री छंद गणपति देवता। ओम गणपते नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशमुक्तं धारिणं रचं च वरदं हस्ते बिर्बिनादं मूषकध्वजं रक्तं लंबोदरं शूर्पकर्णं च रक्तवासं रक्तगन्धालुनादमरतमुक्ते पुष्पे सुपूजितं भक्तामं देवतं जगत्कर्णं परुचमनुचं आविर्तं च सृष्टते प्रकृते पुरुषार्थम् एवं ध्यायति यो नित्यं स योगी सवितां वरः। नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमोस्तुते लंबोदरं तंत्राच विघ्नेशाशिने शिवसुताय श्रीवरदमूर्ते नमो नमः। एतदाथर्वशीर्षदीते स ब्रह्मुदाय कल्पितते स सर्वविघ्नेद्बध्यन्ते स सर्वतं सुखमदते। ओम सपाच्य महापातां प्रमुच्यते सायामदिनो दिवसकृतं पापनाशयति प्रातब्धिरयनो रात्रिं पापनाशयति साय प्रातः प्रयुज्याननो आपानि सन्ति सर्वत्राधर्नि नोपविते भवत धर्मार्थका मोक्षर्च विन्दति इदम् अथर्वशीर्ष शिष्यां न देयं यो यदि मोहाद्यस्ति सह पापीयान् भवतीं सहस्रवर्णदां यः काममदिते न तेन सन्नादितम् अनेन गणपतिविच्चितं स वाङ्मी भवतीं चतुर्थं मास्य जपति स विद्यानां भवतीम् इत्सत्स्वरवाक्यं ब्रह्माणोद्यावरं विद्यात् न बिभेति कदाचिन ये दुर्वाङ्कुररजति स वैभवमपनो
भवति यो यो लो लाजर्यति स यशोवान् भवति स मेधावान् भवति यो मोदकांसरयजति स वाङ्मयां फलमावेन्ति यः समर्जति सः सर्वलभते सः सर्वलभते सः सर्वलभते अष्टब्राह्मणां संयं गृह्यत्वा सर्ववर्चस्वी भवति सवर्चस्वी भवति सूर्यग्रहेण महानन्द्या प्रतिमासन्निध्यो वा जप्त्वां सिद्धमन्त्रो भवति महाविद्यात् प्रत्युम्ते महादोषात् प्रत्युम्ते महापातात् प्रत्युम्ते सः सर्वविद्दत्त भवति सः सर्वविद्दत्त भवति य एव वेद इत्युन्निश्चितः ॐ सह नाभवतु सह नौ भुनक्तु सह वीर्यकरवहे तेजस्वी दाधानमस्तु वा वीर मा वीरवन्ये ॐ कद्रभर्णेति शृण्मयां देवा भद्रपशोऽयं क्षणिर्भियात्र स्थिरेत्रङ्गे तुष्ट्वा तु निभिः वशेम देव हितं यदायुः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति न पुषाः विश्ववेदाः स्वस्ति नत्योभ्य अरिष्टमेनिः स्वस्ति नो बृहस्पतादु ॐ शान्ति शान्ति शान्ति। अथ संकटनाशं गणेशस्तोत्रं श्रीगणेशाय नमः। नारद उवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावास स्मरन् नित्यम् आयुकामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्रं चतुर्थं लम्बोदरं पंचमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायक एकादश गणपति द्वादशी तु गजानन द्वादशैतानि नामानि त्रिसन्ध्यात् पठेत् नर न च विद्या तस्य सर्वसिद्धिकारे प्रभो विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्र मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्भर्मार्थं फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयात् अष्टभ्यो ब्राह्मणभ्यश्च लिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादः इति श्रीनारदपुराणे संकटनाशं नाम गणेशस्तोत्र सम्पूर्णम्।